ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಎಲ್ಲ ದೇವರಿಗೆ ವರ ಕೊಡುವ ಹರಿಪ್ರಿಯೆ ಮಾತೆಯ ಒಂದು ಅತಿ ದುರ್ಲಭ ಮಂತ್ರವನ್ನು ಇಂದು ನಾವು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಹರಿಪ್ರಿಯೆ ತಾಯಿಯನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜೀವನದ ಅಂಧಕಾರ ಅಂದರೆ ಕತ್ತಲೆ ದೂರವಾಗಿ ಜೀವನದಲ್ಲಿ ಬೆಳಕು ತುಂಬುತ್ತದೆ ಬೇಡಿದ ವರದಾನ ಸಿಗುತ್ತದೆ ಲಕ್ಷ್ಮಿ ಮಾತೆಯ ಜೊತೆ ಶ್ರೀಹರಿ ದೇವರ ಕೃಪೆಯು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಹಾಗೂ ಲಕ್ಷ್ಮಿ ಮಾತೆ ಮತ್ತು ಶ್ರೀಹರಿ ದೇವರು ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸುತ್ತಾರೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮೊದಲು ಲಕ್ಷ್ಮೀ ತಾಯಿಗೆ ದೀಪವನ್ನು ಹಚ್ಚಿ ಏಕೆಂದರೆ ದೀಪವು ಅಂಧಕಾರವನ್ನು ದೂರ ಮಾಡುತ್ತದೆ ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ ಬಂಧುಗಳೇ ನಿಮಗೆ ಅಜೀರ್ಣವಾದಾಗ ನಿಂಬೆಹಣ್ಣನ್ನು ಈ ರೀತಿ ಉಪಯೋಗಿಸಿ ನಿಂಬೆಹಣ್ಣಿನ ಅರ್ಧ ಭಾಗವನ್ನು ತೆಗೆದುಕೊಂಡು ಅದರ ರಸವನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಈ ರಸಕ್ಕೆ ಸ್ವಲ್ಪ ಉಪ್ಪನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿಕೊಂಡು ಊಟದ ಅರ್ಧ ಗಂಟೆಯ ಮೊದಲು ಸೇವಿಸಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಅಜೀರ್ಣದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ಹರಿಪ್ರಿಯೆ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ನಮಸ್ತೆ ಸರ್ವ ವರದಾಸಿ ಹರಿಪ್ರಿಯೆ भोदीप ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते वरदासि वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये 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 भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम् वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम । वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये, भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका।, भो अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये। भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां अन्धकार वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते वरदासि वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये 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 भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते वरदासि हरिप्रिये। भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये। भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भो भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये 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 भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानाम वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते, नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासिहरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भो भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भोदीपत्वं ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां हरिप्रिये भोदीप ब्रह्मरूपा अन्धकारनिवारका नमस्ते सर्वदेवानां वरदासि हरिप्रिये भो दीपत्वं ब्रह्मरूपा अन्धकारनिवारका